नमस्ते अस्तु जन्मने बाहुभ्यां मुपते नमः यादयशुस्थिवतमा शिवं भगवते दनुः शिवाकरव्याय कवतया नो रुद्रमरुणाय याते प्रथमो देव्यो विजयो मङ्गलः एते नागं रुद्रो अदितो दिक्षुस्कृता सहस्रसो विश्रावण्ये भगवयो कर्तमीलकीयो विलोहितः उदैनं गोपालुसन्नदुसन्नुदार्यः उदैनं विश्वाभूतानि त्रिविश्वं गौरयातिनः नमोऽस्तु नीलकरीवाय सहस्राक्षाय वीरुषे अतो ये अस्ति संसारो हंसेभ्यो करण्यप्राप्ता भगवो ममानः विघ्नः समर्पितमः हस्ते भगवताविने क्षेत्राणां पतये नमो नमः नमो नमः नमो रोहिताय स्तवते वृक्षाणां पतये नमो नमः वज्ररोगाय पतये नमः नमः दिव्याय नमो नमः आसीनेभ्यो दयामः कवभ्यो जागृभ्यश्च वो स्वापतिभ्यश्च वो नमः यन्दिभ्यश्च वो नमो नमः गणाभ्यश्च नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः यज्ञेनानीभ्यश्च वो नमो नमः नमस्तक्षभ्यो लगाय भगायभ्यो स्वरभ्यश्च वो नमो नीलग्रीवाय श्रीगण्डाय नमः कवधे च युक्तकेशाय च समन्ताभ्राक्षाय समन्वये नमो गिरिधाय च श्रीविष्टाय नमो भन्याय च कक्षाय युजिधेमरे च नमस्ते स्नेहजौढेसे च नमो परिधाय च नमः कूप्याय च वाभ्याय च नमो वर्ष्याय च वधाय च नमो भाग्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुभाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः प्रज्ञाय च पशुपते च नमः उग्राय च भीमाय च नमो अग्रेवताय च दुर्देवताय च नमो हन्त्रे च हंसे च नमो उग्रे वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः सम्भवे च वयो भवे च नमस्काराय पयस्कराय नमो शिवाय च नमः तीर्थाय च गुल्याय च नमः भार्याय च वर्याय नमः निंसराय च कक्षानाय च हरित्याय नमो लोक्याय च लोक्याय तेभ्यो देवानां हृदयेभ्यो नमो विष्णेभ्यो जयोश्चराय प्रणितो मनो महात्मनो मनुषुघोषमान असे देवास्तं रक्षाचनो अधीच देव रूह्यालचना कर्मायच्छद्विबर्ह सुहिस्रोत्रं गप्तस्तदं युवानं मृधान भीमा महत्त्वमुग्रं रोणाचरित्रे रुद्रास्तवानो अन्येन्ते अस्मिन् वपन्तु सेनाः परिणो रुद्रस्य हेकिरणक्तुपरिद्वेषस्य मतीर्घ्नो आवस्तिरावाग्नस्तु मेढुस्तोकाय तनयाय मीढुस्तम शिवतम शिवो न सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वासन आचार बाहुस्त्वेहतये पासामेषो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधीक्षागं सहस्रयोजनासिति गन्धाः सर्व अध क्षमाक्षरा नीलग्रीवय अय्यभृदयं यदाः ये तीर्थानि प्रचरन्तः श्रवन्तो भूयागुंश्च सहस्रयोजने वदन्वानीतं महसि नमो रुद्रेभ्यो पृथिवीर्ये अन्तरिक्षे दिवे येषामन्नो भातवरम्
शवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्राचीर्दशसिद्धोरेभ्यो आत्मामृतात् यो रुद्रोऽग्नव्योऽप्सयो ओषधिष्यक्षते देशस्य एक्ष्वायामहे सौमनस्साय रुद्राम् नमो विद्येवते वसुरान्तिः పంతులు గారు ప్రసాదం కడిగేశారు కదా.